अन्वयरचना। अस्मिन् शीर्षके वयमिदानीम् अन्यस्य श्लोकस्य अन्वयरचनां पश्यामः। श्लोकः एवमस्ति: धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः। पदविभागः एवं भवति: धृष्टकेतुः, चेकितानः, काशीराजः च वीर्यवान्, पुरुजित् कुन्तिभोजः च शैब्यः च नरपुङ्गवः। अत्र चतुर्षु स्थानेषु सन्धिः अस्ति। धृष्टकेतुः चेकितानः, काशीराजः च, कुन्तिभोजः च, शैब्यः च इति एतेषु स्थानेषु सन्धिः अस्ति। सन्धिविभागं कृत्वा प्रदर्शितमपि अस्ति। इदानीं वयं वाक्यविश्लेषणं कुर्मः। आदौ क्रियापदं किमिति अस्माभिः अन्वेष्टव्यं। वस्तुतः अस्मिन् श्लोके क्रियापदं नास्ति। वयं जानीमः यत्र क्रियापदं नास्ति तत्र अध्याहर्तव्यम् इति। अत्र अस्ति इति क्रियापदम् अध्याहर्तव्यम्। अतः क्रियापदम् अस्ति इति। सर्वाणि प्रथमाविभक्त्यन्तरूपाणि एव अत्र सन्ति। यथा धृष्टकेतुः, चेकितानः, काशीराजः, वीर्यवान्, पुरुजित्, कुन्तिभोजः, शैब्यः, नरपुङ्गवः। एतानि सर्वाणि अपि प्रथमाविभक्त्यन्तानि रूपाणि सन्ति। तैः सह च इति अव्ययम् अस्ति। च इत्यस्य अव्ययस्य त्रिवारं प्रयोगः कृतः अस्ति। अत्र वीर्यवान् इति, नरपुङ्गवः इति च पदद्वयं विशेषणमस्ति। वीर्यवान् इति पदं तु काशीराजस्य विशेषणं भवति। नरपुङ्गवः इति पदं तु शैब्यः इत्यस्य विशेषणं भवति। च इत्यस्य अव्ययस्य यद्यपि त्रिवारं प्रयोगः कृतः अस्ति, तत्र तु एकः चकारः समुच्चयार्थे प्रयुक्तः अस्ति। अन्वये तस्य उपयोगः भवति। अन्यस्य चकारद्वयस्य अन्वये अधिकः लाभः नास्ति। सामान्यतः श्लोकरचनाप्रसङ्गे पादपूरणार्थं केषाञ्चित् अव्ययानां प्रयोगः क्रियते। तथा अत्र पादपूरणार्थं चकारस्य प्रयोगः कृतः अस्ति इति मन्तव्यम्। इदानीं वयम् अन्वयरचनां कुर्मः। अस्ति इति क्रियापदम् अध्याहृतमस्ति अस्माभिः। तदुद्दिश्य प्रश्नः करणीयः अस्ति। अस्ति, कः अस्ति? उत्तरं भवति धृष्टकेतुः। पुनः कः अस्ति? चेकितानः। पुनः कः अस्ति? काशीराजः। अत्र काशीराजस्य विशेषणम् अस्ति इति उक्तमस्ति। अतः अग्रिमप्रश्नः भवति, कीदृशः काशीराजः? उत्तरं भवति वीर्यवान् काशीराजः। पुनः कः अस्ति? पुरुजित् अस्ति। पुनः कः अस्ति? कुन्तिभोजः अस्ति। पुनः कः अस्ति? शैब्यः च अस्ति। शैब्यस्य एकं विशेषणमस्ति। अतः पुनः प्रश्नः भवति, कीदृशः शैब्यः? उत्तरं तु नरपुङ्गवः शैब्यः इति। अस्य श्लोकस्य तात्पर्यम् एवमस्ति। दुर्योधनः आचार्यं
द्रोणं वदन् अस्ति, एतेषां पाण्डवानां सेनायां कीदृशाः महारथाः सन्ति इति चेत् धृष्टकेतुः अस्ति, चेकितानः अस्ति, काशीराजः अस्ति। सः काशीराजः अत्यन्तं पराक्रमी अस्ति। तथैव पुरुजित् अस्ति, कुन्तिभोजः अस्ति, नरश्रेष्ठः शैब्यः अपि अस्ति। ततः अग्रिमः श्लोकः अस्ति, युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। पदविभागः एवं भवति, युधामन्युः च विक्रान्तः उत्तमौजाः च वीर्यवान् सौभद्रः द्रौपदेयाः च सर्वे एव महारथाः। सन्धिः एवं भवति, युधामन्युः च उत्तमौजाः च सौभद्रः द्रौपदेयाः च सर्वे एव। एतेषु स्थानेषु सन्धिः अस्ति। इदानीं वाक्यविश्लेषणं कुर्मः। वस्तुतः अस्मिन्नपि श्लोके क्रियापदं न दृश्यते। अत्र अस्माभिः क्रियापदद्वयम् अध्याहर्तव्यं भवति, अस्ति इति सन्ति इति। किमर्थमिति चेत् कर्तृपदं कुत्रचित् एकवचनमस्ति, कुत्रचित् बहुवचनमस्ति। अतः अस्ति सन्ति इति क्रियापदद्वयमपि अध्याहर्तव्यं भवति। प्रथमाविभक्त्यन्तानि रूपाणि एतानि सन्ति, युधामन्युः, विक्रान्तः, उत्तमौजाः, वीर्यवान्, सौभद्रः। एतानि सर्वाणि रूपाणि एकवचनान्तानि इति अस्माभिः स्मर्तव्यं। तथैव बहुवचनान्तानि एतानि सन्ति, द्रौपदेयाः सर्वे महारथाः। अत्रापि चकारस्य त्रिवारं प्रयोगः अस्ति, एव इत्यस्य एकवारं प्रयोगः अस्ति। एवं च एव इति अव्ययद्वयस्य प्रयोगः कृतः अस्ति। स्मर्तव्यः एकः अंशः अस्ति। अस्मिन् श्लोके उत्तमौजाः इति यः शब्दः प्रयुक्तः अस्ति, तस्य एकवचनं रूपं तत्। उत्तमौजाः, उत्तमौजसौ, उत्तमौजसः इति प्रथमाविभक्तौ रूपाणि भवन्ति। अत्र तु एकवचनं प्रयुक्तमस्ति, उत्तमौजाः इति। इदानीं श्लोकस्य अन्वयरचनां कुर्मः। आरम्भे एव उक्तमस्ति क्रियापदद्वयम् अध्याहर्तव्यमिति। आरम्भे अस्ति इत्येतस्य क्रियापदस्य अध्याहारं कुर्मः। अस्ति, कः अस्ति? युधामन्युः अस्ति। युधामन्योः एकं विशेषणमस्ति। अतः प्रश्नः करणीयः, कीदृशः युधामन्युः? उत्तरं भवति विक्रान्तः युधामन्युः। पुनः कः अस्ति? उत्तमौजाः अस्ति। तस्यापि विशेषणमस्ति। कीदृशः उत्तमौजाः? वीर्यवान् उत्तमौजाः। पुनः कः अस्ति? सौभद्रः अस्ति। इदानीं द्वितीयस्य क्रियापदस्य अध्याहारं कुर्मः। द्वितीयं क्रियापदमस्ति सन्ति इति। अतः सन्ति। के सन्ति? सर्वे एव सन्ति। एव इति अव्ययस्य योजनं तत्र कुर्मः। सर्वे एव सन्ति। कीदृशाः सर्वे सन्ति? महारथाः सर्वे सन्ति। पुनः के सन्ति? द्रौपदेयाः सन्ति। एवम् अस्य श्लोकस्य
अन्वयरचना भवति। अस्मिन् श्लोके प्रयुक्तानां त्रयाणां शब्दानां विषये किञ्चित् चिन्तनं कुर्मः। एकः शब्दः अस्ति सौभद्रः। सुभद्रायाः अपत्यं पुमान् सौभद्रः। सुभद्रायाः पुत्रः अभिमन्युः इत्यर्थः। तथैव द्रौपदेयाः। द्रौपदेयाः इत्युक्ते द्रौपद्याः पुत्राः। द्रौपद्याः अपत्यानि पुमांसः द्रौपदेयाः। द्रौपद्याः पञ्चपुत्राः आसन्। ते च उपपाण्डवाः इति कथ्यन्ते। तेषां नामानि तु प्रतिविन्ध्यः, सुतसोमः, श्रुतवर्मा, श्रुतवीर्यः, शतानीकः इति पञ्चजनाः उपपाण्डवाः। अन्यः एकः शब्दः अस्ति महारथः इति। महारथशब्दस्य कः अर्थः इति चेत् एकोदशसहस्राणि योधयेत् यस्तु धन्विनां शस्त्रशास्त्रप्रवीणश्च विज्ञेयः स महारथः इति। नाम यः 10,000 धनुर्धरान् सम्मुखीकर्तुं प्रभवति सः महारथः इति उच्यते। सः शस्त्रे शास्त्रे च प्रवीणः भवेत्, सः एव महारथः। श्लोकस्य तात्पर्यम् एवमस्ति। दुर्योधनः वदति अस्यां पाण्डवसेनायाम् अत्यन्तपराक्रमी युधामन्युः अस्ति। वीर्यवान् उत्तमौजाः अस्ति। सुभद्रायाः पुत्रः अभिमन्युः अस्ति। द्रौपद्याः पञ्चपुत्राः उपपाण्डवाः सन्ति। एते सर्वेपि महारथाः एव सन्ति। अग्रिमः श्लोकः अस्ति अस्माकं तु विशिष्टाये तान्निबोध द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। पदविभागः एवं भवति। अस्माकं तु विशिष्टाः ये तान् निबोध द्विजोत्तम नायकाः मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। अत्र विशिष्टाः ये, नायकाः मम, अस्माकं तु संज्ञार्थं तान् इति एतेषु चतुर्षु स्थानेषु सन्धिः अस्ति। इदानीं वाक्यविश्लेषणं कुर्मः। अस्मिन् श्लोके क्रियापदद्वयमस्ति। प्रथमं क्रियापदमस्ति निबोध। प्रथमाविभक्त्यन्तानि रूपाणि सन्ति ये विशिष्टाः नायकाः। द्वितीयान्तं रूपमस्ति तान् इति। षष्ठीविभक्तेः प्रयोगः अस्ति अस्माकम् इत्यत्र। एकम् अव्ययमस्ति तु इति। एतद् श्लोकस्य पूर्वार्धे। अनन्तरभागे ब्रवीमि इति क्रियापदमस्ति। प्रथमाविभक्त्यन्तं पदमस्ति अहम्। द्वितीयान्तं पदमस्ति तान्। षष्ठीविभक्त्यन्तानि रूपाणि सन्ति ते मम सैन्यस्य इति। अन्यदेकम् अव्ययमस्ति संज्ञार्थम् इति। इदानीम् अन्वयरचनां कुर्मः। आदौ उक्तमस्ति अस्माभिः श्लोके यावन्ति क्रियापदानि भवन्ति तावन्ति वाक्यानि भवन्ति इति। अत्र क्रियापदद्वयमस्ति, निबोध इति, ब्रवीमि इति। अतः अत्रापि वाक्यद्वयं सम्भवति। प्रथमं वाक्यं परिशीलयामः। तत्र द्विजोत्तमा इति तु सम्बोधनमस्ति। आरम्भे तत्पदं वदामः, हे द्विजोत्तमा।
निबोध इति क्रियापदम्। कः निबोध? निबोध इत्यस्य कर्तृपदं तु त्वम् इति, किन्तु तस्य श्लोके प्रयोगः नास्ति। त्वम् इति कर्तृपदम् अध्याहर्तव्यम्। कान् निबोध, तान् निबोध, तेषां विशेषणमस्ति। अतः कीदृशान् तान् निबोध? ये नायकाः पुनः सन्ति इति क्रियापदम् अध्याहर्तव्यम्। ये नायकाः सन्ति तान् निबोध। ते च नायकाः कीदृशाः? अतः प्रश्नः कीदृशाः नायकाः, विशिष्टाः नायकाः। केषां नायकाः? अस्माकं नायकाः। एवम् एकस्य वाक्यस्य अन्वयरचना। द्वितीये वाक्ये ब्रवीमि इति क्रियापदमस्ति। तस्य कर्ता तु अहम् इत्येव। अतः अहं ब्रवीमि। कान् ब्रवीमि? तान् ब्रवीमि। तान् नाम ये नायकाः सन्ति तान् ब्रवीमि इत्यर्थः। कस्य नायकान्? सैन्यस्य नायकान्। एतद् सैन्यं कस्य? अतः प्रश्नः भवति कस्य सैन्यस्य? मम सैन्यस्य इति उत्तरम्। एतद् सर्वं किमर्थं ब्रवीमि अहं? किमर्थं ब्रवीमि? संज्ञार्थं ब्रवीमि। कस्य संज्ञार्थं? ते संज्ञार्थं। ते नाम तव संज्ञार्थम् अहं ब्रवीमि। तात्पर्यं जानीमः। वस्तुतः कुरुक्षेत्रयुद्धे तस्मिन् काले भूमण्डले यावन्तः राजानः आसन् सर्वेपि समवेताः इति वक्तुं शक्यते। अतः दुर्योधनः वदन्नस्ति अस्माकं सैन्येपि सन्ति वीराः, विशिष्टाः सन्ति। अस्माकं सैन्ये ये विशिष्टाः सन्ति तान् सर्वान् अपि अहं भवतः ज्ञापनार्थं कथयामि के के सन्ति इति उक्त्वा सः वदन्नस्ति मम सैन्ये ये ये नायकाः सन्ति तान् भवतः संज्ञार्थम् अहं कथयामि।